भगवद गीता का चतुर्थ अध्याय ज्ञान कर्म संन्यास योग। ज्ञान की, कर्म और संन्यास की प्राप्ति के लिए इस योग को पढ़े, समझे और आचरण में लाए। श्री भगवान वाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान् मनवे प्राह मनुरिक्ष्वाकव प्रेयवितम् एवं परम्परा प्राप्मिमं राजर्षयो विदुः स कालेने महता योगो नष्ट परन्तप स एवायं मयात्यद्यं योगप्रोक्तपुरातनं भक्तोऽसि मे सखा चेति रहस्यं ये तदुत्तमम्। अर्जुनवाच अपरं भवतो जन्म परं जन्म विवस्वत कथमेतत् विजानीयां त्वमादौ प्रोक्तवानिति। श्री भगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि शनं प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यमेवं यो वेति तत्त्वतं त्यक्त्वा देहं पुनर्जन्म नेति मामिति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिता बहवो ज्ञानतपसां पूता मद्भावमागता ये यथा मां प्रपद्यन्ते तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशं काङ्क्षन्त कर्मणां सिद्धिं यजन्त इह देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्णमया सृष्टं गुणकर्मविभागशं तस्य कर्तारमपि मां विद्य कर्तारं ययं न मां कर्माणि लिम्पन्ति न मे कर्म फलेष्वः इति मां यो विजानाति कर्म भिन्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मे तस्मात् त्वं पूर्वे हि पूर्वतरं कृतं किं कर्मेति क्वयोऽप्यत्र मोहितां तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणोऽपि बोद्धव्यं च विकर्मणम् अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्न कर्मकृतं यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधां त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयम् कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीयत चितात्मा त्यक्त सर्वपरिग्रहं शारीरं केवलं कर्मं कुर्वन्नाप्नोति किल्बिषम् यदच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः शमसिद्धावसिद्धौ च कृत्वापि न निबध्यते गत्सङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसं यज्ञायाचरत कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्मवि ब्रह्माज्ञो ब्रह्मणाहुतं ब्रह्मेतेन गन्तव्यं ब्रह्म कर्म समाधिनं दैवमिवापरे यज्ञं योगिनः परिभाषते ब्रह्मज्ञानावपरे यज्ञं यज्ञेनो
यज्ञैनो वपु जूयति श्रोत्रादीनिन्द्रियाणन्ये संयमाग्निषु जूयति शब्दादीन् विषयान्यन्यम् इन्द्रियाग्निषु जूयति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नौ जूयति ज्ञानदीपिते द्रव्ययज्ञा तपोयज्ञा योगयज्ञा तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयशंसितव्रताः अपाने यूयति प्राणं प्राणे अपानं तथा परे प्राणापानगतिं रुदध्वा प्राणायापरायणाम् अपरे नियताहारा प्राणान् प्राणेषु यूयति सर्वेऽपि यज्ञविदौ यज्ञक्षपीतकल्मषाम् यज्ञशिष्टामुदभुजो यान्ति ब्रह्म सनातनम् नायं लोकस्य यज्ञस्य कुतोऽन्यः पुरुषतम् एवं बहुविद्या यज्ञाः वितता ब्रह्मणो मुखे कर्मज्वान् विद्धि तान् सर्वान् नैवं ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमय यज्ञाज्ञानयज्ञपरन्तपं सर्वकर्माखिलं पार्थं ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदीक्षन्ति ते ज्ञानं ज्ञानी तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं याशजि पाण्डवं येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतं सर्वज्ञानप्लवेनैव ऊजिनं सन्तरिष्यसि यथेथासि समिद्धो भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्ध कालेनात्मनि विन्दति श्रद्धावा लभते ज्ञानं तत्परसयतेन्द्रियं ज्ञानं लब्ध्वा परां शान्ति चिरेणाधिगच्छति अज्ञश्चाश्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसंन्यस्तत्कर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्माद् ज्ञानसम्भूतं यस्तं ज्ञानासीनात्मनं चित्त्वेनं संशयं योगमातिष्ठोतीत भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यास योग नाम चतुर्थोऽध्यायः सम्पूर्णम्। ओम।